श्रीपद्माकवचं नारायण उवाच। शृणु विप्रेन्द्रपद्मायाः कवचं परं शुभं पद्मनाभेन यद्दत्तं ब्रह्मणेनाभिपद्मके सम्प्राप्य कवचं ब्रह्म तत्पद्मे ससृजे जगत्। पद्मालया प्रसादेन स लक्ष्मीको बभूव सः पद्मालयावरं प्राप्य पद्माश्च जगतां प्रभुः। पाद्मेन पद्मकल्पे च कवचं परमात्मुतं दत्तं सनत्कुमाराय प्रियपुत्राय धीमते। कुमारेण च यद्दत्तं पुष्कराक्षाय नारद यद्रुत्वा पठनात् ब्रह्मा सर्वसिद्धेश्वरो महान् परमैश्वर्यसंयुक्तः सर्वसम्पत्समन्वितः यद्रुत्वा च धनाध्यक्षः कुबेरश्च धनाधिपः स्वायम्भुवो मनुः श्रीमन् पठनात् वारणाद्यतः प्रियव्रतोत्थानपादौ लक्ष्मीवन्तौ यतो मुने पृथुः पृथ्वीपतिः सद्यो ह्यभवद्वारणाद्यतः। कवचस्य प्रसादेन स्वयं दक्षः प्रजापतिः धर्मश्च कर्मणां साक्षी पाता यस्य प्रसादतः यद्रुत्वा दक्षिणे बाहो विष्णुः क्षीरोदशायितः भक्त्या विदत्ते कण्ठे च शेषो नारायणांशकः यद्रुत्वा वामनं लेभे कश्यपश्च प्रजापतिः सर्वैर्देवाधिपः श्रीमान् महेन्द्रो धारणाद्यतः राजा मरुत्तो भगवान् भवद्वारणाद्यतः त्रैलोक्याधिपतिः श्रीमान् नहुषो यस्य धारणात् विश्वं विजिज्ञे खड्वाङ्गः पठनाद्वारणाद्यतः मुचुकुन्दो यतः श्रीमान् मान्धातृतनयो महान् सर्वसम्पत् प्रदस्यास्य कवचस्य प्रजापतिः ऋषिच्छन्दश्च बृहती देवी पद्मालया स्वयं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः पुण्यबीजं च महतां कवचं परमाद्भुतम्। ॐ ह्रीं कमलवासिन्यै स्वाहा मे पातु मस्तकं श्रीं मे पातु कपालं च लोचने श्रीं श्रियै नमः। ॐ श्रीं श्रियै स्वाहेति च कर्णयुग्मं सदावतु। ॐ श्रीं क्लीं महालक्ष्मै स्वाहा मे पातु नासिकाम्। ॐ श्रीं पद्मालयायै च स्वाहा दन्तान् सदावतु। ॐ श्रीं कृष्णप्रियायै च दन्तरद्रं सदावतु। ॐ श्रीं नारायणेशायै मम कण्ठं सदावतु। ॐ श्रीं केशवकान्तायै मम स्कन्दं सदावतु। ॐ श्रीं पद्मनिवासिन्यै स्वाहा नाभिं सदावतु। ॐ श्रीं संसारमात्रे मम वक्षः सदावतु। ॐ श्रीं ॐ कृष्णकान्तायै स्वाहा पृष्ठं सदावतु। ॐ ह्रीं श्रीं श्रियै स्वाहा च मम हस्तौ सदावतु। ॐ श्रीनिवासकान्तायै मम पादौ सदावतु। ॐ ह्रीं श्रीं क्लीं श्रियै स्वाहा सर्वाङ्गं मे सदावतु। प्राच्यां पातु महालक्ष्मीराग्रेयां कमलालया पद्मा मां दक्षिणे पातु नैऋत्यां श्रीहरिप्रिया पद्मालया पश्चिमे मां वायव्यां पातु सा स्वयं उत्तरे कमला पातु चैशान्यां सिन्धुकन्यका नारायणी च पातु द्वमुदो विष्णुप्रियावतु सन्ततं सर्वतः पातु विष्णुप्राणादिका मम इति ते कथितं वत्स सर्वमन्त्रौघविग्रहं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं सुवर्णपर्वतं दत्त्वा मेरुतुल्यं द्विजायते यत्फलं लभते धर्मी कवचेन ततोऽधिकं गुरुमभ्यर्च विधिवत् कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहो स श्रीमान् प्रतिजन्मनि अस्ति लक्ष्मीगृहे तस्य निश्चला शतपूरुषं देवेन्द्रैश्चासुरेन्द्रैश्च सोवद्यो निश्चितं भवेत् स सर्वपुण्यमान् धीमान् सर्वयज्ञेषु दीक्षितः स श्रातः सर्वतीर्थेषु यस्येदं कवचं गले यस्मै कस्मै न दातव्यं लोभमोह भयैरपि गुरुभक्ताय शिष्याय शरण्याय प्रकाशयेत् इदं कवचमज्ञात्वा जपे लक्ष्मी जगत्प्रसूं कोटिसङ्ग्रां प्रजप्नोति न मन्त्रः सिद्धिदायकः इति श्रीब्रह्मवैवर्ते महापुराणे तृतीये गणपतिकण्ठे अष्टत्रिशतमोऽध्याये नारदनारायणसंवादे श्रीलक्ष्मीकवचम्।